दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीत् राममगस्त्यो भगवान् ऋषिः। समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम् जयावहं जपे नित्यमक्षयं परमं शिवम्। शमन मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। पाति कपस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पतिः। कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्थिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्ट्वा मार्ताण्डं शुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भो दितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेदी रुग्यजः सामपारगः घनवृष्टिरपामित्रो विन्ध्यविधिप्लवङ्गमः आतपी मंडले मृत्युः पिंगलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामापि तेजस्वी द्वादशात्मनमोऽस्तु ते
पश्चिमायात्रये नमः। ज्योतिर्कणानां पतये दिनाधिपतये नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मातांडाय नमो नमः। नाच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। नमोऽग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिग्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वै शरविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वै त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यतागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रितो राघव प्रयातात्मवान्। आदित्यं जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। स
सर्वयत्नेन महता वधे तस्य धृतो भवत्। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति आदित्यहृदयं संपूर्णम्। पुत्रः
शङ्कः शिशिरनाशनः। वृष्टिरपामित्रो विन्ध्यविधिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। क्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामापि तेजस्वी द्वादशात्मनमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणाना पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। प्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। नमोऽग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। चामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिग्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत् ेष वर्षत्येष गभस्तिभिः। येष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। कृतमश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वैष रविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वै नमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि।
स्वर्गामचयतागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रितो राघवा प्रयातात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराजं यशुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्ने महता वधे तस्य द्रुतो भवत्। अथर्वीरवद निरीक्ष्य रामं मुदितवानः। परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति आदित्यहृदयं सम्पूर्णम्। ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितं रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्य ब्रवीत् राममगस्त्यो भगवान् समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम्। जयावहं जपे नित्यमक्षयं परमं शिवम्। प्रशमन मायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। लोकान् पाति कपस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पतिः। ऋतुकर्ता प्रभाकरः। आदि
कृतूनां फलमेव
कृत्यानि लोकेषु सर्वैष रविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वै न मेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यतागतम्। एतत् श्रुत्वा महातेजा नष्टशोको सुप्रितो राघवा प्रयातात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथर्विरवदनिरीक्ष्य रामं मुदितवान् निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति आदित्यहृदयं सम्पूर्णम्। श्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्य ब्रवीत् राममगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यां सनातनम्। येन सर्वा नरीन् वत्सा समरे विजयिष्यसि। शत्रुविनाशनम् जयावहं जपे नित्यमक्षय्यं परमं शिवम्। शमनः मायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनम्।
भुवनेश्वरम्। सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः, एष देवासुरगणान् लोकान् पाति कपस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः, महेन्द्रो दनदः कालो यमः सोमो यपाम्पतिः। ऋतुकर्ता प्रभाकरः, आदित्यः सविता सूर्यः, खगः पूषा गवस्थिमान्, सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः, सप्तसप्तिर्मरीचिमान्, तिमिरोन्मथनः शम्भुस्त्वष्ट्वा मार्ताण्डं शुमान्, हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः, अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेदी रुग्यजस्सामपारगः, घनवृष्टिरपामित्रो विन्ध्यविधिप्लवङ्गमः, मण्डले मृत्युः पिङ्गलः सर्वतापनः, कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः, तेजसामापि तेजस्वी द्वादशात्मनमोऽस्तु ते। नमः पूर्वाय गिरये, पश्चिमायाद्रये नमः, ज्योतिर्गणानां पतये दिनाधिपतये नमः। सहस्रांशो आदित्याय नमो नमः, नम उग्राय वीराय सारंगाय नमो नमः, नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। नाच्युतेशाय सूर्याय दित्यवर्चसे, भास्वते सर्वभक्षाय रौद्राय वपुषे नमः, नमोऽग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने, कृतघ्नाय देवाय ज्योतिषां पतये नमः।
तमोभिनिग्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतमश्चैव क्रतूनां फलमेव च यानि कृत्यानि सर्वैष रविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वै त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम चयतागतम्। एतत् श्रुत्वा महातेजा नष्ट शोको भवत्तदा धारयामास सुप्रितो राघवा प्रयातात्मवान्। आदित्यं जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथर्विरवदनिरीक्ष्य रामं मुदितमानः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति आदित्यहृदयं सम्पूर्णम्। ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीत् राममगस्त्यो भगवान् समरे
विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यमक्षयं परमं शिवम्। शमन मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो यपाम्पतिः। ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्थिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्ट्वा मार्ताण्डं शुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेदी रुग्यजः सामपारगः घनवृष्टिरपामित्रो विन्ध्यविधिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामापि तेजस्वी द्वादशात्मनमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय
भक्षाय रौद्राय वपुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः चामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिग्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत् वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा कृतमश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यतागतम् एतत् श्रुत्वा महातेजा नष्ट शोको सुप्रितो राघवा प्रयातात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अधरविरवदनिरीक्ष्य रामं मुदितवान् निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति आदित्यहृदयं सम्पू